सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। वृष्टिधारिणी अनुग्रहवर्षिणी मम जननीं संरक्षतु, तां रोगात् निवारयतु। हे जगदम्ब, लोकाः समस्ताः सुखिनो भवन्तु, अस्मान् सर्वान् पातु। मम सर्वाणि दायित्वानि समाप्तानि, शीघ्रमेव भवतः कमलपादं प्राप्तुमिच्छामि। हे कृष्ण, अद्य विरामदिनं भवतु। अम्ब, अहं भवत्याः पुत्रः गोविन्दः। अधुना अहं वैद्यः अस्मि, न लघुबालकः। स्मरति किम्? निश्चयेन स्मरामि। जननी, औषधं स्वीकर्तुं न विस्मरतु। वयं गच्छामः, सायङ्काले पुनर्मिलामः। राम राम। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। पितामही। भोः गोविन्द, किमर्थं जननी पितामही इति आह्वयसि? जननी इत्येव वद। वद वद, जननी वद। जननी। आगच्छ, भोजनाय गच्छावः। आगच्छ आगच्छ गच्छावः, आगच्छ। नमस्ते महोदय। नमस्ते भगिनी, मम पुत्रस्य कृते भिक्षां देहि भगिनी। भवती गोविन्द महोदयस्य जननी खलु? कृपया आगच्छतु, उपविशतः। अहम् आगमिष्यामि। अस्तु। गोविन्द महोदय, अहं विद्या। नमस्ते विद्या भगिनी। भवतः जननी मम गृहे अस्ति। भवतः पुत्रः अपि अत्रैव अस्ति। सा भिक्षां याचते। सर्वं कुशलं किम्? भवन्तं सूचयामि इत्याशयेन आहूतवती। क्षम्यतां भगिनी, मम जनन्याः स्मृतिभ्रंशरोगः जातः। सा अतीतं स्मरति, किन्तु यदा कदा वर्तमानं विस्मरति। यावदहं न आगमिष्यामि, कृपया तां तावत् स्वगृहे एव उपविशयतु इति प्रार्थये। क्लेशां क्षमां याचे। चिन्ता नास्ति महोदय। अस्तु, तथैव करिष्यामि। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। गोविन्द, क्षम्यतां गीते, यद् मम जनन्या कृतं तत् सुतराम् अनुचितम्। सत्यमेव, गणेशस्य कृते असम्यक् एतादृशव्यवहारः। किन्तु सा यत् कृतवती तत् अबोधेनैव किल। ज्ञात्वा तु कदापि न करोति एवं। सा मम जननी अपि, अतः चिन्ता मास्तु। तां किमपि न वदामः। अस्माकं कर्तव्यं तस्याः संरक्षणम् एव। धन्यवादः गीते। जनन्याः परिचारिका अपि तस्याः यथावत् सेवां कर्तुम् आसक्ता अस्ति। प्रायः मया एव चिकित्सालयः त्यक्तव्यः। गृहे स्थित्वा तस्याः सेवा करणीया। नैव गोविन्द, भवतः चिकित्सालये महत्त्वं दायित्वं वर्तते। अहमेव तस्याः संरक्षणाय गृहे तिष्ठामि। चिन्ता न करणीया, सर्वम् अहं पश्यामि। किं वदति गोविन्द? श्रुतं मया।
तव वैद्यव्यवसायः महान् अस्ति खलु। बहु कष्टमनुभूय त्यागेन च भवान् उत्तमवैद्यः अभवत्। अधुना यदि भवान् एतत् कर्म त्यजति तर्हि अस्माकम् एतावान् प्रयत्नः व्यर्थः स्यात्। अपि च गीते भवत्याः कर्म अपि अत्यन्तं महत्त्वपूर्णं। मम निमित्तं कश्चित् अपि त्यागः करणीयः नास्ति। परन्तु जननी अन्यविकल्पा न दृश्यन्ते। दृश्यन्ते एव। गतपरिपालिका उक्तवती किल, कार्यव्यस्तता अस्ति चेत् मां वृद्धाश्रमं प्रति प्रेषयन्तु, नो चेत् एकस्मिन् कक्षे संस्थाप्य द्वारस्य पिधानं भवतु इति। अहो किं वदति मातः? नैव नैव, अहं तादृशः न कदापि कर्तुं शक्नोमि। चिन्ता मास्तु मम प्रियपुत्र, यावत् भवन्तः गृहं न आगच्छन्ति तावदेव द्वारस्य पिधानं भवतु। गृहम् आगत्य तद् उद्घाटयतु। तावत् पर्यन्तम् अहम् ईश्वरनामजपं वा दूरदर्शनं वा किमपि पश्यामि। एषा मम आज्ञा, प्रार्थना न। पितामह्याः आशीर्वादं स्वीकृत्य शीघ्रम् आगच्छ। गोविन्द महोदय, भवतः जननी भवतः गृहे एव पतितवती। कृपया शीघ्रमेव आगच्छतु। किं करणीयं न जानीमः। अस्तु। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। वैद्यमहोदय, मम पुत्रः अपि कदाचित् भवत्सदृशः वैद्यः भविष्यति, किन्तु वयं दरिद्राः, अतः भिक्षां देहि। अम्ब त्वदस्तौ भिक्षाटनाय नितरां न आशीर्वादप्रदानाय एव। एते पवित्रहस्तौ करुणायाः प्रतीकं। शैशवे स्वभोजनं त्यक्त्वा अपि माम् अन्नेन पोषितवती। मम हृदयम् अद्यापि तव ऋणेन निबद्धम् अस्ति। अद्य मया उपर्जितं प्रत्येकं तण्डुलकणं भवत्याः एव दत्ता भिक्षा। तस्मात् त्वमेव सर्वसमृद्धा धनवती। अद्य यदि मम शिरः गौरवेण न उन्नतं तत्तवैव त्यागेन, किन्तु अहं त्वां कक्षे निरुद्धवान्। इदं प्रमाणम् यत् बुद्धिस्वातन्त्र्यं ममैव नष्टं, न तु भवत्याः। गतिहीना अपि मम विद्याभ्यासव्यवस्थानिमित्तं भिक्षाटनमपि कृतवती। अतः सर्वबुद्धिमती धनिका च भवति, न तु दरिद्रा। अम्बा अम्बा अम्बा। वयं भगवन्तं न कदापि साक्षात् द्रष्टुं शक्नुमः। तेन एव सः मातृः प्रेषितवान्, यत् तासु एव साक्षात् ईश्वरानुभवः। मातरः खलु भूमौ विद्यमानाः देवताः। अद्य अम्बा तेषु एव दिव्यदेवेषु एकत्वं प्राप्तवती। अधुना सा अपि अनुग्रहवर्षिणी। नमोऽस्तु ते, नमोऽस्तु ते। प्रियजननी जीवदायिनी प्रियवा